सर्वेति यथा काम फलप्रदा तत्प्रसाद इमां पूजा कर्तुमिहे लभोद्भव सन्निध्यं कुरु मे देव प्रसन्नो भव सर्वदा। विश्वकर्म अर्चने यज्ञे कृपां कुरु विशेषतः। नमो नमस्ते स्फटिक प्रभाय सुश्वेतहराय सुमंगलाय सुपाशहस्ताय यशप्रियाय जलाधिनाथाय नमो नमस्ते। देवदानव संवादे मध्यमाने महोदधो उत्पन्नोसि तदा कुंभ विघृतो विष्णुना स्वयं स्वत्वयि सर्वतीर्थानि देवा सर्वे त्वयि स्थिता त्वयि तिष्ठन्ति भूतानि त्वयि प्राणः प्रतिष्ठता। शिव स्वयं त्वमेवासि विष्णु तत्त्वां च प्रजापति आदित्या वसवो रुद्रा विश्वे देवा सपत्रिका त्वयि तिष्ठन्ति सर्वेपि यथा काम फलप्रदा तत्प्रसादामिमां पूजा कर्तुमिहे लभोद्भवः। पूरा मैहर। थोड़ी।